मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवं हे राम इति रूपम् अभवत्। हे राम इति तत्र हे राम इत्यत्र रूपं कथं सिद्ध्यति इत्युक्ते राम सु इति प्रत्ययः सुप्रत्ययः एकत्वविवक्षायां तावत् सु इति सौजसमौट् इति सूत्रात् सुप्रत्ययः भवति। द्वेकयोर्द्विवचनैकवचने इति एकत्वविवक्षा वर्तते। तथा च सुप्रत्यये सति राम सु इत्यस्ति। सु इत्यत्र उकारः गच्छति। अनन्तरं राम सु इत्यस्ति। राम सु इत्यवस्थायां येङ् ह्रस्वात् सम्बुद्धेः इति सूत्रेण, अर्थात् पूर्वं तावत् एकवचनं सम्बुद्धिः इति सूत्रेण एकवचनस्य सम्बुद्धि इति संज्ञा आसीत्। इदानीं येङ् ह्रस्वात् सम्बुद्धेः इति सूत्रेण किं भवति? येङन्तात् ह्रस्वान्तात् अङ्गात् परे परः हल् लुप्यते सम्बुद्धेः चेत्, सम्बुद्ध्यवयवभूतः वर्तते चेत् तस्य लोपः भवति इति। तथा च सु इत्यस्य लोपः भवति। लोपे सति किं भवति? राम इति, हे राम इति रूपं सिद्ध्यति इति। तत्र चिन्तनादिकं तावत् कृतं। येङ् ह्रस्वात् सम्बुद्धेः इत्यत्र कथम् अन्वयः इत्यादिकं तावत्। तत्र अन्ते तावत् येङ् ग्रहणं किमर्थं क्रियते इति प्रश्नः क्रियते। येङ् किम् इति, येङ् ग्रहणं किमर्थम् इति। यद्यपि येङ् ग्रहणं यदि न भवति तर्हि सूत्रं तावत् एवं भवति, ह्रस्वात् सम्बुद्धेः इति सूत्रं स्यात्। येङ् ह्रस्वात् इत्यत्र येङ् इति नास्ति, तदा ह्रस्वात् सम्बुद्धेः इति। तथा सूत्रार्थः अपि कथं स्यात् तर्हि? ह्रस्वात् परः ह्रस्वात् अङ्गात् परः हल् लुप्यते सम्बुद्धेः चेत् इति, सम्बुद्ध्यवयवः चेत् इति। एवं सति तर्हि किं वक्तव्यं? यत्र येङ् वर्तते, येङन्तात् परे सुप्रत्ययः भवति चेत् तदा तस्य लोपः न स्यात् इति। तस्य लोपः न स्यात्, तदर्थं येङ् ग्रहणं कर्तव्यम् इति वक्तव्यं। परन्तु यत्र येङन्तं वर्तते, उदाहरणार्थं पश्यामः चेत् हरे विष्णो सु, हरे सु इत्यस्ति अथवा विष्णो सु इत्यस्ति। हरे सु इत्यवस्थायां तावत् किं भवति? हरे इत्यत्र येङ् वर्णः वर्तते। एवं विष्णो सु इत्यत्रापि येङ् वर्णः। तस्मात् परे विद्यमानसुप्रत्ययस्य अनेन सूत्रेण लोपः न स्यात्, तदर्थं येङ् ग्रहणं कर्तव्यम् इति वक्तव्यं। तदर्थं येङ् ग्रहणं कर्तव्यम् इति। परन्तु तदर्थमपि येङ् ग्रहणं मास्तु। किमर्थम् इत्युक्ते भवता किमुच्यते इदानीं? येङन्तादिति न वदामः चेत् हरे विष्णो सु इत्यत्र लोपः न भवति इति खलु। परन्तु तत्र पूर्वावस्था तावत् कीदृशी आसीत्? पूर्वावस्था हरि सु विष्णु सु इत्यासीत्। अनन्तरं किं भवति? हरि इत्यत्र विद्यमान इकारस्य वा विष्णु इत्यत्र विद्यमान उकारस्य वा ह्रस्वस्य गुणः इति सूत्रेण गुणः आगच्छति। ह्रस्वस्य गुणः इति सूत्रेण आगामि सूत्रं वर्तते तत्। तथा च तेन सूत्रेण गुणः भवति, तदा हरे इति विष्णो इति वा भवति। परन्तु यदा गुणः भवति, गुणात् पूर्वं कीदृशी अवस्था आसीत्? हरि इत्यासीत्, विष्णु इत्यासीत्। तथा च तादृश अवस्थायाम् एव ह्रस्वात् सम्बुद्धेः इति सूत्रेण सुप्रत्ययस्य लोपः स्यात्। यदा लोपः भवति अनन्तरं तावत् ह्रस्वस्य गुणः इति गुणः स्यात् इति चेत्, भोः पश्यतु, सत्यं तत्र
किं भवति ह्रस्वस्य गुणः इति भवति परन्तु परन्तु यदा तत्र प्रत्ययः नास्ति परे सुप्रत्ययस्य लोपः सञ्जातः ह्रस्वस्य गुणः इति सूत्रे तावत् किं वदति ह्रस्वस्य गुणः स्यात् ह्रस्वस्य गुणः स्यात् कदा इत्युक्ते परे प्रत्यये सति इति तथा च तत्र प्रत्ययः नास्ति लोपः अभवति चेत् कथं भवति तत्र अनेन सूत्रेण इति चेत् पश्यतु तत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण प्रत्ययान्तत्वम् आश्रियते प्रत्यये लुप्ते अपि तन्निमित्तकार्यं भवति इत्यर्थः तन्निमित्तकार्यं भवति इत्युक्ते तदा तत्रापि गुणः स्यादेव अतः गुणः भवति इति कृत्वा तत्र नास्ति समस्या इति चेत् तर्हि भोः पश्यतु एवं सति तत्र किं भवति इत्युक्ते यद्यपि एवं स्थितिः वर्तते प्रथमतः ह्रस्वात् सम्बुद्धेः इति सूत्रेण हरिसु इत्यवस्थायां किं भवति हरिसु इत्यवस्थायां ह्रस्वात् सम्बुद्धेः इत्यनेन सूत्रेण तत्र लोपस्य प्रसक्तिः वर्तते लोपस्य प्रसक्तिः वर्तते एवमेव ह्रस्वस्य गुणः इति सूत्रेण का प्रसक्तिः वर्तते गुणस्य प्रसक्तिः वर्तते तथा च अनयोः मध्ये कस्य वा प्रवृत्तिः भवति प्रथमतः इत्युक्ते यदि अत्र एङ् इति नास्ति तर्हि ह्रस्वस्य गुणः इति सूत्रम् एव अत्र प्रवृत्तिं प्राप्नोति किमर्थम् इत्युक्ते ह्रस्वस्य गुणः इति सूत्रं तावत् परसूत्रं वर्तते अपि च नित्यसूत्रं वर्तते नित्यसूत्रम् इत्युक्ते पूर्वमेव परिभाषाप्रकरणे कश्चन विषयः आगतः तत्र अकृतव्यूहाः पाणिनीयाः इत्यादि स्थले तत्र परनित्य अन्तरङ्ग अपवादानाम् उत्तरोत्तरं बलीयः इति तत्र परिभाषा आगता अर्थात् तत्र परनित्य परात् नित्यं प्रबलं परात् अन्तरङ्गं प्रबलं परात् अपवादं प्रबलम् एवं नित्यात् अन्तरङ्गं प्रबलं नित्यात् अपवादप्रबलम् इत्यादि तत्र निरूपणं कृतं तथा च अत्र किं भवति इत्युक्ते नित्यसूत्रं वर्तते ह्रस्वस्य गुणः इति सूत्रं किमर्थम् इत्युक्ते नित्यसूत्रम् इत्युक्ते विकल्पविरुद्धं सूत्रमिति न पूर्वमेव व्याख्यानं कृतं नित्यसूत्रम् इत्युक्ते कृताकृतप्रसङ्गी यो विधिः सः नित्यः इति कृताकृतप्रसङ्गी अर्थात् भवता ह्रस्वात् सम्बुद्धेः इत्यनेन सूत्रेण सुप्रत्ययस्य लोपः भवतु अथवा न भवतु तत्र ह्रस्वस्य गुणः इति सूत्रं प्रवर्तते एव किमर्थम् इत्युक्ते ह्रस्वस्य गुणः इति सूत्रं तावत् यदि हरि सु इत्यवस्थायां सुप्रत्ययस्य सत्वे अपि तत्र प्रवर्तते एव सुप्रत्ययस्य लोपे कृते तावत् तत्र प्रत्ययलक्षणम् आश्रित्य ह्रस्वस्य गुणः इति सूत्रेण गुणः भवत्येव तथा च कृते लोपे अपि तत्र अनेन सूत्रेण गुणः भवति अकृते अपि गुणः भवति अतः नित्यसूत्रं भवति तथा च नित्यसूत्रं वर्तते इति कृत्वा प्रथमप्रवृत्तिः कस्य सूत्रस्य भवति इत्युक्ते ह्रस्वस्य गुणः इति सूत्रस्यैव भवति तथा च ह्रस्वस्य गुणः इति सूत्रेण गुणे कृते सति तदा किं भवति हरे सु विष्णो सु इति भवति तदा तावत् हरे सु इत्यवस्थायाम् इदानीं येङ् ह्रस्वात् सम्बुद्धेः इत्यत्र येङ् इति पदस्य अदाने ह्रस्वात् सम्बुद्धेः इत्येव भवति चेत् तदा अनेन सूत्रेण लोपः न भवति इत्यर्थः लोपः कुतः ह्रस्वात् परे नास्ति सुप्रत्ययः अतः लोपः न स्यात् तत्रापि लोपसिद्ध्यर्थम् अस्मिन् सूत्रे येङ् इति पदस्य ग्रहणम् आवश्यकम् इत्यर्थः अवगतं वा अनन्तरं रामौ रामाः इति तावत् पूर्ववदेव भवति
प्रथमा विभक्तौ यथा भवति तद्वदेव सम्बोधनप्रथमायामपि भवति। अनन्तरं द्वितीया विभक्तिः वर्तते। द्वितीया विभक्तौ तावत् द्वितीया विभक्तिविवक्षायां तत्रापि एकत्वविवक्षायां किं भवति, सौजसमौट् इत्यादि सूत्रेण अम् प्रत्ययः भवति। तथा च राम अम् इत्यस्ति। राम अम् इत्यवस्थायां किं भवति, यद्यपि प्रक्रिया एवं भवति, राम अम् इत्यवस्थायां तत्र राम अम्, राम इत्यत्र मकारोत्तर अकारस्य एवं अम् इत्यत्र विद्यमान अकारस्य च अकस्सवर्णे दीर्घः इति सूत्रेण दीर्घः प्राप्तः। दीर्घे प्राप्ते तस्य अपवादसूत्रं वर्तते अतो गुणे इति। तथा च अतो गुणे इति सूत्रेण गुणः प्रवर्तते। गुणस्य प्रवृत्तौ तत्र तस्यापि बाधकं वर्तते। परत्वात् किं भवति, प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घः प्राप्तः। यदा पूर्वसवर्णदीर्घः प्राप्तः तदा तस्य बाधकतया इदं सूत्रम् आरभते अमिपूर्वः इति। अमिपूर्वः द्विपदात्मकं सूत्रं वर्तते। अत्र इको यणचि इति सूत्रात् अचि इति पदम् अनुवर्तते। तथा च सूत्रार्थः एवं भवति, अकः अमि अचि परतः पूर्वरूपम् एकादेशः स्यात् इति। अर्थात् अक् वर्णात् परे अमि अचि, अर्थात् अमि अचि इत्युक्ते अम्रूप अच् परे सति अम्रूप अमि अमि तावत् अकारः अज्वर्णः वर्तते। तथा च अम्यचि परतः पूर्वरूपं भवति इति। तथा च राम अम् इत्यवस्थायाम् अत्र प्रथमयोः पूर्वसवर्णः इति सूत्रेण प्राप्तं पूर्वसवर्णदीर्घं प्रबाद्य अनेन सूत्रेण पूर्वरूपं भवति। तथा च रामम् इति रूपं सिद्ध्यति इत्यर्थः। रामम् इति रूपं सिद्ध्यति। तथा च रामम् इति अनन्तरम् अमिपूर्वः इत्यभवत्। तत्र अनन्तरं सूत्रं किं वर्तते, तद्वत् रामम् इति, रामौ इति तावत् जानन्त्येव भवन्तः, रामौ इति। अनन्तरं तावत् रामान् इत्यस्ति। रामान् इति खलु बहुवचनरूपं। रामान् इति रूपं कथं सिद्ध्यति इत्युक्ते, रामशस्, तत्र रामशस् बहुवचनविवक्षायां, तदा एकशेष स्वरूपाणाम् एकशेष एकविभक्तौ इति एकराम तिष्ठति। तदा एकरामशब्दस्य सत्वे रामशस् इत्यस्ति। रामशस् इत्यवस्थायां किं भवति, अनेन सूत्रेण शकारस्य लोपः। किं सूत्रं, लशक्वतद्धिते इति। लशक्वतद्धिते, तत्र लशकु इति एकं पदम्, अतद्धिते इति द्वितीयं पदं। तथा च द्विपदात्मकं सूत्रं वर्तते। लशकु इत्यस्य विग्रहवाक्यम् एवं भवति, लश्च शश्च कुश्च लशकु इति। लश्च कश्च कुश्च एतेषां समाहारः लशकु इति एकवचनं। तत्र समाहारद्वन्द्वसमासस्य कृतत्वात् एकवचनं भवति। इतरेतरद्वन्द्वे तावत् तत्र आक्षेपः स्यात्, बहुवचनं बहुत्वविवक्षायां बहुवचनं स्यात् खलु इति, परन्तु तत्र समाहारद्वन्द्वः विवक्षितः। तथा च लशकु इति, अतद्धिते इति। तथा च किं भवति, उपदेशाजन्नासिक इति सूत्रेण इति अनुवर्तते। तथा च एवं सूत्रार्थः सम्पद्यते। इदानीं प्रत्ययाद्याः लशकवर्गाः इतः स्युः। तत्र तद्धितवर्जप्रत्ययाद्याः आदिर्ङिटुडवः इति सूत्रेण आदि इति पदस्यापि अनुवृत्तिः भवति। तथा च प्रत्यय आद्याः तद्धितवर्जाः प्रत्ययाद्याः लशकवर्गाः इतः स्युः इति सूत्रार्थः। तथा च लकारः शकारः कवर्गश्च एते इतः स्युः इत्यर्थः। इतः भवन्ति। तथा च किं भवति इत्युक्ते अस्मिन् सूत्रे तथा च लशकवर्गाः लकारः शकारः कवर्गः। कु इत्युक्ते कुचुटुतुपु एते उदितः इत्यत्र उक्तत्वात्
कवर्गः इति तथा च एते इतः स्युः इति इत् भवन्ति अनन्तरं तस्य लोपः इति लोपः भवति इत्यर्थः अत्र दलकृत्यचिन्तनं करोति इदानीं तथा च अत्र किम् अभवत् इदानीं राम शस् इत्यत्र शकारस्य लोपः भवति शकारस्य लोपे कृते तदा राम अस् इत्यस्ति राम अस् इत्यवस्थायां प्रक्रिया एवं भवति प्रथमतः अकस्वर्णे दीर्घः इति दीर्घः प्राप्तः तस्य बाधकतया अतो गुणे इति तमपि बाधित्वा पूर्वसवर्णदीर्घः प्रथमयोः पूर्वसवर्ण इति पूर्वसवर्णदीर्घः भवति तथा च रामास् इति रूपं भवति रामास् इति इदानीम् अत्र दलकृत्यचिन्तनं करोति रामास् इत्यवस्थायाम् अत्र लशक्वतद्दिते इत्यत्र किं भवति इत्युक्ते लशक्वतद्दिते इत्यस्ति अत्र लशकु अतद्दिते इति लशक्वतद्दिते इत्यत्र अतद्धिते इति किमर्थम् इति अतद्धिते इति किमर्थं यदि अतद्धिते इति न वदामः तर्हि किं स्यात् इत्युक्ते किञ्चित् सूत्रं वर्तते लोमादिभ्यः शः इति सूत्रं वर्तते लोमादिभ्यः शः इत्यत्र श इति प्रत्ययः भवति लोमशब्दात् शप्रत्ययः भवति तदा लोमशः इति रूपं सिद्ध्यति अत्र शप्रत्ययः न सुप्रत्ययः अपि तु तद्धितप्रत्ययः वर्तते तथा च तस्यापि यदि शकारस्य लोपः स्यात् तर्हि लोमशः इत्यत्र शकारस्य श्रवणं न स्यात् अतः तस्यापि श्रवणार्थं किं कृतवन्तः अतद्धित इति उक्तवन्तः यदि तद्धित भिन्न इति न वदामः तर्हि तद्धितस्यापि शकारस्य लोपः स्यात् तन्मा भूत् इति अत्र अतद्धित इत्युक्तवन्तः इत्यभिप्रायः अवगतं खलु हा अनन्तरं अत्र किं भवति तावदेव अत्र नास्ति विशेषः अनन्तरं सूत्रं वर्तते लशक्वतद्दिते इति सूत्रे वयम् उक्तवन्तः आदिर्ङिटुडवः इति आदिर्ङिटुडवः इति ते आगतवन्तो वा भवतु तदा एवमेव अनन्तरं तत्र लशक्वतद्दिते इति सूत्रे तावत् किं कृतवन्तः आदिर्ङिटुडवः इति सूत्रेण आदिपदस्य अनुवृत्तिः कृतः वर्तते आदिपदस्य अनुवृत्तिः आदिपदग्रहणादेव तत्रापि किञ्चित् वदति मास्तु एतावदेव अलं तन्मास्तु एतावदेव अलम् अनन्तरं किं वर्तते इत्युक्ते तस्माच्चसो न पुंसि इति इदानीं वदति तस्मात् शसः नः पुंसि इति चतुष्पदात्मकं सूत्रं वर्तते इदम् अत्र तस्मात् शशः तस्मादित्युक्ते तत्शब्दः वर्तते अतः सर्वनामशब्दः सर्वनाम्नां पूर्वप्रसक्तप्रधानपरामर्शित्वम् इत्युक्तत्वात् तस्मादित्यनेन सन्निहितपूर्वस्य परामर्शकः भवति अत्र सन्निहितः प्रथमयोः पूर्वसवर्णः इति सूत्रेण विहितः पूर्वसवर्णदीर्घः अस्ति अतः अस्मिन् सूत्रे तत्पदेन कृतपूर्वसवर्णदीर्घस्यैव बोधः भवति परस्य इति पदम् अध्याहृत्य तस्मात् इत्यत्र दिग्योगलक्षणा पञ्चमी तस्मात् इत्युत्तरस्य इति वर्तते खलु परिभाषा तथा च अत्र शसः इति अवयवषष्ठी वर्तते तथा च कृतपूर्वसवर्णदीर्घात् परस्य शसः नः स्यात् शसः नः स्यात् इति सूत्रार्थः अत एव दीक्षितकारः अपि दीक्षितमहोदयः अपि एवमेव कथयति
कृतपूर्वसवर्णदीर्घात् परः यः शसः सकारस्य नः स्यात् पुंसि अर्थात् पुल्लिङ्गे इत्यर्थः। तेन रामास् इत्यस्ति। रामास् इत्यत्र इत्यवस्थायाम् अनेन सूत्रेण नत्वे कृते नकारः भवति। नत्वे कृते तावत् किं भवति, रामान् इति रूपं सिद्ध्यति। रामान् इति रूपं, रामान् इति तथा च एवं पदं सिद्धं भवति। अत्र किञ्चित् दलकृत्यचिन्तनं करोति। दलकृत्यचिन्तनं किमित्युक्ते अत्र पश्यतु, पुंसि इति किम् इति। पुंसि पुंसि इति किम् इत्युक्ते पुल्लिङ्गे एव नकारः भवति इति। किमर्थम् इत्युक्ते इदानीं मतिशब्दः विद्यते। मतिशब्दः, मतिशब्दस्य तावत् द्वितीया बहुवचनं कथं भवति इत्युक्ते मतिं मति मतीः इति भवति। यदि अत्रापि मतिशस् इत्यवस्थायां पूर्वसवर्णदीर्घः आगच्छति, यदि पूर्वसवर्णदीर्घः आगच्छति तदनन्तरम् अपि कृतपूर्वसवर्णदीर्घात् नः स्यात्, शसः नः स्यात् इत्युक्ते अत्रापि नत्वं स्यात्। अत्र पुंसि इत्युक्तत्वात् पुल्लिङ्गः नास्ति इति कृत्वा तत्र न भवति इत्यर्थः। अवगतं खलु? हा, एवमेव अत्र सूत्रे तस्मात् चसो नपुंसि इत्यस्ति। तस्मादिति किमर्थं? तस्मादिति पदं मास्तु इति चेत् तर्हि किं स्यात्, इदानीं एतान् गाः पश्य इत्यस्ति। एतान् गाः पश्य इति पुल्लिङ्ग एव, गाः इति पुल्लिङ्गः। तत्र किं भवति, गाः इत्यत्र यद्यपि गोशब्दः गोशब्दस्य किं भवति इत्युक्ते तत्र ओकारस्य गोशस् इत्यस्ति। गोशस् इत्यवस्थायां तत्र किं भवति इत्युक्ते औतोंशसोः इति सूत्रेण ओकारस्य स्थाने आत्वं भवति, आकारः भवति। आकारः भवति चेत् तदा किमभवत् इत्युक्ते गास् इत्यस्ति। यद्यपि गोस् इत्यस्ति, गोस् इत्यत्र गोशस् इत्यवस्थायां गोस् इति भवति, तदा ओकारस्य स्थाने आत्वं भवति। परन्तु तत्र पूर्वसवर्णदीर्घः न कृतः, पूर्वसवर्णदीर्घः नागतः, अथापि तत्र गास् इति रूपं भवति, गाः इति, गास् इति। यदि पूर्वसवर्णदीर्घ तस्मादिति पदं न स्यात् तर्हि किं स्यात्, अवर्णात् परे विद्यमानस्य शसः सकारस्य अत्रापि नकारः स्यात्। एवं सति गान् इति, एतान् गान् पश्य इति अनिष्टं रूपं सञ्जायेत। तन्मा भूदित्येतदर्थम् अत्र तस्मात् इति पदस्य अनुवृत्तिः कृता वर्तते इत्यभिप्रायः। अनन्तरं सूत्रं भवति अट्कुप्वाङ् नुं व्यवायेपि इति। अत्र प्रक्रियां तावत् समापयामि। रामास् इत्यत्र नकारः आगत्य रामान् इति रूपं भवति। तत्र पुनः आक्षेपं करोति, तत्र नकारस्य णत्वं स्यादिति अट्कुप्वाङ् नुं व्यवायेपि इति सूत्रेण आक्षेपं करोति। परन्तु तत्र अधिकविषयः वर्तते, दलकृत्यचिन्तनादिकं वर्तते, अतः तदनन्तरं पश्यामः। श्वः पाठः नास्ति मम। श्वः मम श्वशुरः मासिकश्राद्धः विद्यते, अतः श्वः पाठः नास्ति, परश्वः कुर्मः। भवतु, रात्रौ चिन्तनं वक्तुं शक्नुवन्ति भवन्तः 9 वादने। भवतु।